त्रयेनैव ज्ञायते ततः प्रकाशं भवति इति एकं वाक्यं महीयतां श्रूयते। इदानीं वयं कथम् एतत् भवति इति ज्ञातवन्तः। अत्रैव कलाशालायाम् एके गरीयाः विद्वांसः प्राध्यापकाः के नारायणभट्टाः इति आसन्। यद्यपि अहं न तेषां विद्यार्थी, तथापि तेषां बहूनि निरूपणानि अहं प्रसङ्गात् केषुचित् प्रसङ्गेषु कृतवान्। कुत्रापि कन्फ्यूजन् इति उच्यमानस्य स्खलनस्य वा अन्यादृशदोषस्य वा नैव अवकाशः। यत् वक्तव्यं तद्विषये सम्पूर्णज्ञानम्। एवं निरूपणेऽपि न कापि अनुपपत्तिः, न किमपि स्खालित्यम्। एवम् एतादृशाः गुणाः अस्माभिः विद्यार्थिभिः सर्वैरपि पुररीकर्तव्याः। एवम् एतेषां विदुषाम् अनुग्रहात् अस्माकमपि विद्यार्थिषु एते गुणाः आगच्छन्तु इति सम्प्रार्थ्य एतेभ्यः नमोवाकं समर्पयामि। इदानीं द्वैतवेदान्तानुसारेण विद्वद्भिः हरिदासभट्टमहाभागैः अधिकरणस्यैकस्य निरूपणम्। श्रीगुरुभ्यो नमः। यद्यपि अत्र किञ्चित् अधिकरणस्य विषयः प्रस्तोतव्यः इति वयं सूचिताः, तदिदं घातकारीयं सञ्जातं मणिद्राविडशास्त्रीमहाभागैः प्रथमाध्यायस्य द्वितीयपादे द्वितीयम् अधिकरणम् अत्र अनुदितम्। मया च तृतीयम् अधिकरणम् अनुद्यते। तत्र प्रथमाधिकरणे आहत्य 8 सूत्राणि भवन्ति। द्वितीये अधिकरणे भवद्भिः इदानीं ज्ञातरीत्या सूत्रद्वयम्, तृतीयेऽस्मिन् अधिकरणे सूत्रद्वयं भवति इति सूत्रद्वयात्मकम् इदं भोक्तृत्वाधिकरणम् अथवा गुणाधिकरणम्। पूर्वम् अतृत्वाधिकरणम्, इदानीं शास्त्रे महाभागैः अनुदितम् अधिकरणम् अतृत्वाधिकरणम्। अयं विशेषः अद्वैतभाष्ये विचार्यत्वेन गृहीतं वाक्यं कठोपनिषद्गतम्। द्वैतभाष्ये पुनः सर्वं वा अस्ति इति तदधिके रवित्वम् इति वाक्यं विषयवाक्यत्वेन प्रेरितम्। अस्मिन् अधिकरणे नाम गुहाधिकरणे गुहां प्रविष्टौ आत्मानो हि तद्दर्शना विशेषणाच्च इति सूत्रद्वयमस्ति। अस्मिन् अधिकरणे विचार्यत्वेन गृहीतं वाक्यं कठोपनिषद्गतम्। यस्य ब्रह्म च क्षत्रं च इति यद्वाक्यम् इदमिदानीं शाङ्करभाष्यानुसारेण पूर्वाधिकरणे विचारितं तदुत्तरत्र विद्यमानं वाक्यं ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे छायातपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च विनाशिकेता इति इदं वाक्यं कठोपनिषदि पठ्यते। परोक्षक्रियाः वेदाः देवाः। यथा पूर्वस्मिन् वाक्ये यच्छब्दप्रयुक्तः एवम् अत्रापि विशेष्यवाचकं किमपि पदम् अनुक्त्वा ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्थे छायातपो ब्रह्मविदो विदन्ति पञ्चाग्नयो ये च विनाशिकेताः। उभौ प्रस्तुतौ तौ द्वौ इति अत्र लिखितम्। सर्वत्र विचार्यत्वेन उपस्थितम्। तत्र पूर्वाधिकरणे सर्वं वा अस्ति इति तदधिकेः इति अदितिप्रातिपदिकपदं
अस्तृत्वम् अन्यतरम् आसीत्। तत्र वैदिकसिद्धान्ते इयं व्यवस्था अस्ति। प्रथम अध्यायः समन्वयाध्यायः। अत्र ब्रह्मशब्दोक्त सकलगुणपूर्तित्यर्थं श्रौत न वाक्यानि श्रौतपदानां समन्वयः ब्रह्मणि प्रथमाध्याये क्रियते। ते च शब्दाः श्रौताः शब्दाः चतुर्विधाः अन्यत्र प्रसिद्धाः उभयत्र प्रसिद्धाः अन्यत्रैव प्रसिद्धाः तत्र प्रसिद्धाः। तत्र प्रसिद्धाः नाम भगवति प्रसिद्धाः नारायणादिशब्दाः समन्वयितव्यत्वेन न विवक्षिताः यतः सन्देहो नास्ति। अतः अन्यत्र प्रसिद्धः उभयत्र प्रसिद्धः अन्यत्रैव प्रसिद्धस्य शब्दः चतुर्षु पादेषु समन्वय्यते। तत्र प्रथमपादे अन्यत्र प्रसिद्धस्य नामात्मकशब्दस्य समन्वयः। आनन्दमयः अभ्यासः आकाशस्तलिङ्गाः इत्यादयः तथानुगमाः इति अन्यत्र प्रसिद्धाः शब्दाः समन्विताः नामात्मकाः। द्वितीये अस्मिन् पादे अन्यत्र प्रसिद्धलिङ्गात्मकशब्दसमन्वयः क्रियमाणः विद्यते। यथा प्रथमे अधिकरणे सर्वगतत्वं सर्वत्र प्रसिद्धोपदेशः इति प्रथमं सूत्रं सर्वगतत्वं भगवति समन्वितं। द्वितीये सूत्रे अष्टाचराचरघटना इत्यत्र चराचर अतृत्वनामक लिङ्गं पुनः भगवति समन्वितः। अत्र पातृत्वं समन्वितम् इति पातृत्वलिङ्गसमन्वयात् अध्यायकालसङ्गतिः अस्य अधिकरणस्य अस्ति। तत्र ऋतं पिबन्तौ इत्यत्र ऋतशब्दस्य अयमर्थः सुकृतफलम्। ऋतशब्दः पुण्ये सुकृते पठ्यते। अतः ऋतं पिबन्तौ नाम पुण्यफलं पिबन्तौ। सुकृतस्य लोके सुकृतं लोकं नाम यदच्चैनं पुण्यनिर्मिते अस्मिन् शरीरे ऋतं पिबन्तौ सुकृतस्य लोके छायातपौ इत्युक्तं तयोः। तथा च पुण्यफलभोक्तारौ अस्मिन् देहे विद्यमानौ छाया आतपौ। छाया नाम वृक्षच्छाया, आतपः नाम सौरालोकः। छायातपौ अस्य अर्थः सिद्धान्तभेदेन विद्यते। तत्र विद्या अविद्यावद्वाचकौ इति कश्चन सिद्धान्तः। छायातपौ इव नाम छाया नाम सुखस्य संकेतः, आतपः दुःखस्य संकेतः। एवञ्च सुखदुःखप्रदौ इत्यर्थः। तथा च अस्मिन् सुकृतलोके ऋतं पिबन्तौ द्वौ श्रूयेते अस्मिन् कारकवाक्ये। तौ द्वौ कौ इति प्रश्नः। ईश्वरः भवितुं नार्हति जीव एव भवेत् इति पूर्वपक्षः। यतः अत्र ईश्वरग्रहणे अनुपपत्तिद्वयम्। ईश्वरस्य पुण्यफलमातृत्वं पुण्यफलभोक्तृत्वं जीवे भवेत्। ईश्वरस्य पुण्यमपि नास्ति पापमपि नास्ति। पापफलभोक्तृत्वं वा पुण्यफलभोक्तृत्वं वा भगवति न सम्भवति इति कृत्वा सुकृतफलभोक्तृत्वं ऋतभोक्तृत्वं भगवति न सम्भवति। तस्मात् ऋतं पिबन्तौ इत्यत्र ऋतपानकर्ता नैव विष्णुः न ब्रह्मा। अपि च ऋतं पिबन्तौ इति द्विवचनं श्रूयते। द्वित्वं ब्रह्मणि भाषितं। ब्रह्मपि एकमेवाद्वितीयम्। अतः विभक्त्यर्थस्य द्वित्वस्य ब्रह्मणि भाषितत्वात् ऋतं पिबन्तौ इति शब्देन उक्तः नैव ब्रह्म उक्तं नैव ब्रह्म किन्तु जीव एव भवेत्। जीवस्य द्विवचनं कथम् इत्येतत् अस्मिन् शरीरे यथा जीवः तिष्ठति तथा ब्रह्मापि नियामकत्वेन तिष्ठति। एवञ्च ऋतं पिबन्तौ इत्यनेन जीवब्रह्मणि दृश्यते। तत्र आश्रित्वं जीवस्यैव। चर्चिणो यान्ति
तत्र केचन पुरुषाः शस्त्रधराः केचन अक्षत्रिणः अदापि क्षत्रिणो यान्ति इत्युच्यते। एवम् अत्र शरीरे विद्यमानो जीवेश्वरः तत्र जीवः पुण्यफलस्य भोक्ता ईश्वरः अभोक्ता अथापि क्षत्रिणो यान्ति इति वदति। सुकृतस्य भोक्ता रौ कीर्तितौ जीवेश्वरौ तत्र भोक्ता परं जीव एव। तस्मात् जीवस्यैव अत्र सुकृतफलभोक्तृत्वेन प्रस्तावः न तु ब्रह्मणः इति पूर्वपक्षः। यद्यपि अत्र जित्वम् ईश्वरपरस्ते ब्रह्मपरस्ते बाधकम् इत्युक्तम्, अथापि संख्यायाः क्वचित् देवीषु अविवक्षितत्वं दृश्यते। यथा पूर्वमीमांसायां ग्रहं सम्मानस्ति इत्यत्र उद्देश्यवाचकपदगतग्रहम् अर्थविशेषः, तत्र एकवचनस्य एकत्वसंख्यायाः विवक्षा नास्ति, उद्देश्यगतत्वा इत्यर्थः। तत्र ऋतं पिबन्तौ इति औप्रत्ययमुच्य द्वित्वसंख्याम् अविवक्षित्वा ब्रह्मपरस्येन यद्यपि योजयितुं शक्यः, अथापि तत्र उद्देश्यवाचकपदगतसंख्याया एव विवक्षा, परन्तु तत्र विधेयत्वेन अविवक्षा इति वक्तुं न शक्यते। अपि च तत्र ग्रहम् इत्यत्र एकत्वसंख्या परम्परया विवक्षिता इति वक्तुं शक्यते। यथा ग्रहाणां बहुत्वे एकैको एकैकस्मिन् ग्रहे एकत्वमस्त्येव इति कृत्वा प्रत्येकस्मिन् एकत्वं गृहीत्वा एकत्वं विवक्षितुं शक्यं, परन्तु अत्र द्वित्वं ब्रह्मणि अद्वितीये कथमपि योजयितुं न शक्यमिति कृत्वा ऋतं पिबन्तौ इत्यत्र भातृत्वं केवलं जीवस्य न तु ब्रह्मणः, तथा च क्षत्रिज्ञाने ऋतं पिबन्तौ इति प्रस्तावः इति पूर्वपक्षः। यद्यपि पूर्वस्मिन् अधिकरणे आनन्दमयाधिकरणे द्वैतसिद्धान्तानुसारेण आनन्दमयोऽध्यासात् इति सूत्रम् आनन्दमयशब्दपरपठित अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमय चतुर्णामपि शब्दानां ब्रह्मपरत्वं समर्थितम्। यथा आनन्दमयः अभ्यासादित्यनेन ब्रह्मशब्दाभ्यासः आनन्दमयस्य ब्रह्मत्वे हेतुः स हेतुः पञ्चत्वपि प्रकरणेषु समानः इति कृत्वा अन्नमयादीनां पञ्चानामपि ब्रह्मत्वं स्वीकृतम्। एवञ्च पञ्चत्वसंख्या यदि ब्रह्मणि उपपन्ना तर्हि विश्वसंख्यां उपपद्यते इति शङ्का यद्यपि स्यात्, तथा च पूर्वपक्षस्य इदं बीजं न भवितुमर्हति। विश्वसंख्या भगवद्ग्रहणे ब्रह्मग्रहणे बाधिका इति शङ्का दुर्बला। यतः पञ्चत्वमस्ति चेत् विश्वं सुतरां भवितुमर्हति। अथापि तत्र अन्नमयादिशब्दाः न केवलं रूढशब्दाः किन्तु यौगिकाः। अतः एकस्मिन्नेव ब्रह्मणि अन्नमयत्वगुणयोगेन प्राणमयत्वगुणयोगेन एकस्मिन्नेव ब्रह्मणि पञ्चत्वविवक्षाम् अन्तरापि उपपादयितुं शक्यते। अतः पञ्चशब्दवाच्यत्वमस्ति इति कृत्वा व्यक्तिभेदः अनावश्यकः। तथा च आनन्दमयाधिकरणे पूर्वस्मिन् अधिकरणे पञ्चत्वं नोक्तमिति कृत्वा द्वित्वं बाधकं भवत्येव। तस्मात् जीवेशयोरेव ग्रहणं युक्तं न तु ब्रह्मणः। तस्मात् ऋतं पिबन्तौ इति वाक्यं ब्रह्मपरम् ईश्वरपरं कथमपि भवितुं नार्हति इति पूर्वपक्षः। तत्र सूत्रयामासः सूत्रकारः ॐ गुहां प्रविष्टौ आत्मानौ हि तद्दर्शनात्। गुहां प्रविष्टौ सुकृतस्य लोके इत्यस्मिन् वाक्ये सुकृतलोकप्रविष्टौ हृदयगुहां प्रविष्टौ आत्मानौ नाम भगवतः परमेश्वरस्य ब्रह्मणः रूपद्वयम्। तत्र अयं देहः, देहस्य अन्तः जीवः। यथा अयं देहः जीवस्य भवति, जीवः भगवतो देवस्थाने स्थितः। एवञ्च अस्मिन् देहे भगवान्
रूपद्वयेन तिष्ठति देहनियामकं रूपम् आत्मा इति जीवनियामकं रूपम् अन्तरात्मा इति एवञ्च गृहां प्रविष्टौ आत्मानम् इत्यर्थः आत्म अन्तरात्मरूपेण ब्रह्मैव अत्र हृदयगुहां प्रविष्टम् अस्ति एवञ्च द्वित्वम् आत्म अन्तरात्मरूपभेदेन भगवति युक्तम् इति कृत्वा गुहां प्रविष्टौ आत्म अन्तरात्मरूपद्वयं प्रविष्टं रूपद्वयं भवितुमर्हति तत् दर्शनम् इत्यत्र श्रुतिध्वानम् उक्तं सूत्रकारेण धर्मा समन्तौ त्रियुतं व्यापकौ तयोर्दृष्टिं मातयित्वा जगामः इति ऋग्मन्त्रः अत्र धर्मा नाम दीप्तौ प्रकाशमानौ धर्मा इति धर्मौ समन्ता इति समन्तौ व्याप्तौ धर्मा समन्तौ त्रिवृतं नाम तेजो अवर्णात्मकम् इदं शरीरं व्यापकौ आपकौ भगवतः आत्म अन्तरात्मरूपद्वयं तेजो अवर्णादिसृष्टम् इदं शरीरं व्यापकरूपद्वयं व्याप्नोति व्याप्य तिष्ठति तयोर्दृष्टिं युजमानः तयोः भगवतः आत्म अन्तरात्मरूपयोः दृष्टिं प्रीतिम् अधिगतमानः मातरिष्वा जगामः वायुदेवः मुख्यप्राणः शरीरं प्रविष्टवान् इत्यस्मिन् श्रुतौ भगवतः आत्म अन्तरात्मेति रूपद्वयम् अस्मिन् शरीरे तिष्ठति इत्युक्तं तदा च तद्दर्शनः भगवतः रूपद्वयं शरीरे तस्मिन् श्रुत्या दर्शितमस्ति इति कृत्वा ऋतं पिबन्तौ ब्रह्मणः रूप आत्मान्तरात्मा नामकौ इति भगवतः रूपद्वयम् इति सिद्धान्तः अत्र पूर्वपक्षे बालकत्वेन उक्तमस्ति ऋतपानकर्तृत्वं सुकृतफलभोक्तृत्वं कथम् पुण्यफलभोक्ता भवति किल जीवः आत्मान्तरात्मरूपयोः सुकृतव्रतं पिबन्तु इति शब्दार्थः संरक्ष्यते सुकृतफलभोक्तृत्वम् इति यद्यपि भगवतः सुकृतफलभोक्तृत्वं विहितं स्वाङ्कृपर्णा तैजासकाय तयोरन्यः पिप्पलं स्वाद्वर्ति अस्मिन् शरीराख्य वृक्षे सुवर्णद्वयं जीवः ईश्वरः तयोः अन्यः जीवः पिप्पलं कर्मफलं स्वादु अस्ति अनर्थन्नन्यः अभिधातयः भगवान् ब्रह्म तु अनर्थः सुकृतफलं नैव अशान्ति एवञ्च भगवतः सुकृतफलभोक्तृत्वं श्रुत्या विहितमस्ति एवञ्च ऋतं पिबन्तु इत्यत्र ऋतपानकर्तृत्वं सुकृतफलभोक्तृत्वं भगवतः कथं संगच्छते इति पूर्वपक्षस्य उत्थानः भाष्यकारेण सह तत्र बृहत्संहितावाक्ये उदाहरणमस्ति आत्मान्तरात्मेति हरिः एक एव द्विधा स्थितः सुखं पिबत्यसौ नित्यं नासुकम्प हरिस्थिते तथा अस्मिन् वाक्ये बृहत्संहितावाक्ये आत्म अन्तरात्मेति रूपद्वयेन हृदयं प्रविष्टः हरिः सुखं पिबति पुण्यफलं सुखं पिबति न असुखं पिबति दुःखं नैव पिबति एवञ्च सुकृतफलस्य सुखस्य भोक्तृत्वं भगवतः ब्रह्मणः अस्मिन् वाक्ये बृहत्संहितावाक्ये श्रुतं तस्मात् आधर्वणे अनश्नन्दन्यः इत्यस्य अनश्नन् नाम फलं न भुङ्क्ते इत्यस्य अर्थः सुकृतफलं सुखं न भुङ्क्ते इति नार्थः दुःखं न भुङ्क्ते इत्यर्थः एवञ्च श्रुत्या भोक्तृत्वं निषिद्धं भोक्तृत्वं विहितम् एवञ्च निषिद्धं भोक्तृत्वं दुःखभोक्तृत्वं विहितं भोक्तृत्वं सुखभोक्तृत्वम् एवञ्च अत्र ऋतं पिबन्तु इत्यत्र सुकृतफलभोक्तृत्वम् उक्तम् इति कृत्वा अस्मिन् शरीरे सुकृतफलभोक्तृत्वं विष्णोः अथवा ब्रह्मणः रूपद्वयात्मकस्य सम्भवति तस्मात् नात्र
पूर्वपक्षयुक्त पादकं सङ्गच्छति यत्र आथर्वणे अनर्थन्यः इत्युक्तं तत्रैव अत्र वाक्ये तस्येदाहुतिफलं स्वादु अग्रे तस्येदाहुतिफलं स्वादु यः अनर्थपूर्वं प्रस्तुतः सः स्वादुतिफलम् अस्ति इति अथर्वणे एव उक्तम् एवञ्च अनर्थम् इत्यर्थः पापफलं दुःखं न स्नाति सुकृतफलं पुण्यफलं सुखम् अस्मात् एव तदिदं गीतायां सप्तमुक्तं श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायम् अत अयं चरेण ईश्वरः गृहीत्वैतानिन्यादित्यतः ईश्वरः अधिष्ठाय मनश्चायं विषयानुपसेवते एवं यथा जीवः पञ्चेन्द्रियैः वाक्यान् विषयान् भुक्त्वा सुखम् अनुभवति तथा अयम् भगवानपि पञ्चेन्द्रियाणि अधिष्ठाय तथा विषयान् अनुभूय सुखम् अनुभवति तथा च सुकृतफलभोक्तृत्वं भगवतः सङ्गच्छति इति गुहां प्रविष्टौ आत्मानोः तद्दर्शनम् यद्यपि अत्र सूत्रविज्ञानः किञ्चित् यद्यस्तयोः अत्र समन्वयितव्यलिङ्गमस्ति पार्थक्यम् एवञ्च ऋतं पिबन्तौ कौ इति प्रश्नः ऋतं पिबन्तौ इति वक्तव्यम् आसीत् ऋतं पिबन्तौ तद्दर्शनम् तत्र तत्तु समन्वया इति सूत्रेण तत्तु इति अनुवर्तते आनन्दमयः अभ्यासः आनन्दमयः तत्तु नवब्रह्मैव अभ्यासः इति यज्ञः तत्र ऋतं पिबन्तौ तत्तु नाम ब्रह्मैव सुकृतलोके शरीरे ऋतं पिबन्तौ तत्तु तद्दर्शनम् तथा च सूत्रविज्ञानः एवं स्यात् पूर्वपक्षानुसारेण ऋतं पिबन्तौ तद्दर्शनम् परन्तु सूत्रविज्ञानः अपि गुहां प्रविष्टौ आत्मानौ इति धातुनिर्देशः अनावश्यकः पक्षनिर्देशः आवश्यकः अनुवर्तते तथा च ऋतं पिबन्तौ इत्यनुक्त्वा गुहां प्रविष्टौ इति किमर्थम् आत्मानम् इति त्यक्तुं शक्यम् अनुवर्तते इति शङ्कायाम् अत्र ऋतं पिबन्तौ इति यदि उच्येत तर्हि जित्वं कथम् इति शङ्कायाः उत्तरकारेण सूचितं न स्यात् गुहां प्रविष्टौ इत्युक्ते ईश्वरस्य लिङ्गमपि उक्तं जित्वस्यापि समाधानं यतः गुहां प्रविष्टत्वं ब्रह्मण एव यो वेदनिहितं गुहायां परमेव्योगन् गुहानिविष्टत्वं श्रुतिषु उपनिषत्सु ब्रह्मण एव उच्यते इति कृत्वा गुहानिविष्टत्वं लिङ्गमस्ति ऋतं पिबन्तौ ईश्वरस्य रूपद्वयम् इत्यत्र सूचयितुं सूत्रकारः गुहां प्रविष्टौ इति शब्दं निर्दिष्टम् अपि च गुहां प्रविष्टस्य शब्देन भगवतः रूपद्वयमस्ति इत्यपि उक्तम् अत एव आत्मानौ इति पक्षनिर्देशः कृतः यतः तत्तु इत्युक्ते एतस्य जित्वं कथम् इति शङ्का तथैव तिष्ठेत तत्परिहारार्थम् आत्मानौ इत्युक्तम् आत्मानौ इति शब्देन आत्मा अन्तरात्मा उभयत्रापि शब्दः इति भगवतः रूपद्वयमस्ति इति कृत्वा तत्र जित्वम् उपपन्नम् एवञ्च ऋतं पिबन्तौ भगवतः आत्मान्तरात्मानौ इत्यत्र लिङ्गसूचनार्थं गुहां प्रविष्टौ इति शब्दः सूचितः तत्र जित्वं कथम् इति बाधकपरिहारार्थम् आत्मानौ इति शब्दः निर्दिष्टः तथा च गुहां प्रविष्टौ आत्मानौ तद्दर्शनम् गुहां प्रविष्टौ आत्मानमेव न तु जीवेश्वरो दर्शनम् इति गृह्णन्ते दर्शनम् प्रकरणात् इति उत्तरं विशेषणात् इति उत्तरम् उत्तरस्य यस्येषु नीचाराणाम् अक्षरं ब्रह्म तत्परम् अभयम् इति शतां पारम् इत्यर्थः अत्र
तत्र ईजानानां यस्तेषु ईजानानां नाम संसारधरणनिच्छतां यः हेतुः भवति हेतुत्वं यस्तेषु विहरणः इति हेतुत्वं भगवतस्पदिष्टम् इति विशेषणात् उत्तरस्य अक्षरशब्देन ब्रह्मशब्देन हेतुत्वेन विशेषणाच्च अत्र ब्रह्मैव रसपानकशब्देन विवक्षितमस्ति इत्यर्थः। एवञ्च ऋतं पिबन्तौ कृतस्य लोके गुहां प्रविष्टौ परमे परार्थे परमे इत्यत्र सर्वोत्तमे इत्यर्थः परार्थे इत्यस्य परेभ्यः वृद्धे समृद्धे जीवोत्तमे भगवान् आत्म अन्तरात्मैः रूपत्वेन अस्मिन् शरीरे मुख्यप्राणस्य अन्तः तिष्ठति इति परमे परार्थे स्थित्वा परार्थे जीवान्तरेभ्यः उत्तमे जीवोत्तमे परमे नाम सर्वोत्तमे आयौ कृतं पिबन्तौ आत्मानौ तिष्ठतः छायातपौ ब्रह्मविदो वदन्ति भगवतः एतद् रूपद्वयं छायातपौ नाम यदि छाया आतपत्वम् एकस्य विरुद्धं परन्तु प्रतियोगिभेदेन अनिरुद्धम् तत्र छायाशब्देन सुखम् उपलक्षितम् आतपशब्देन दुःखम् उपलक्षितम् भगवान् अन्तरात्मरूपेण सर्वेषु जीवेषु स्थित्वा दुर्जनानां दुष्टकर्मकर्तॄणां यः पापं करोति तस्य दुःखं ददाति आतपं ददाति यः सत्कर्म करोति तस्य छायां ददाति नाम सुखं ददाति एवञ्च सुखदुःखदातृत्वेन छायातपौ इमौ आत्म अन्तरात्मानौ तथा च छायातपौ ब्रह्मविदो वदन्ति पञ्चाग्नयः ब्रह्म इत्यादि पञ्चाग्नयः त्रिनाचिकेताः त्रिवारम् अनुष्ठितनाचिकेताग्नयः आत्मान्तरात्मरूपद्वयं छायातपादिव वदन्ति इति अत्र आठकमन्त्रे प्रस्तुतं भगवतः रूपद्वयमेव न तु क्षत्रिज्ञानेन जीवे भोक्तृत्वम् ईश्वरस्य अनशनम् इत्येव योजनीयम् इति कृत्वा ऋतपानकर्तारौ आत्म अन्तरात्मा एव इति अस्य अधिकरणस्य सिद्धान्तः। यद्यपि इयं कलाधारा बहु प्रसिद्धयशसां प्रातस्मरणीयानां महतां विदुषाम् आवासस्थानमस्ति यतते सिद्धाः उत्तमो वीरराघवाचार्याः बहवः विदुषाः इतः विद्वत्ताम् अधिगम्य शास्त्रमधिगम्य बहुशास्त्रेषु निष्णाताः दिगन्तः निष्णान्तकीर्तयः क्रियन्ते तस्यां कलाकारायां सूर्यस्य पुरतः दीपस्यैव अस्माकं कश्चन अवतारः इति अस्मद्वय अयम् अनुग्रहः इति मन्यमानः अस्माकं व्यापारः विरमामि। सिद्धान्तापेक्षया द्वैतसिद्धान्तस्य अस्ति बहु वैलक्षण्यम् अधिकरणरचनाक्रमात् इति अस्माभिः अधिकं श्रूयते। तथा द्वैते अद्वैते च कानिचन सूत्राणि पूर्वपक्षरूपाणि कानिचन सिद्धान्तरूपाणि इति श्रूयते। द्वैतवेदान्ते तावत् सर्वाण्यपि सूत्राणि सिद्धान्तरूपाणि एव। एतादृशानि बहूनि वैलक्षण्यानि अस्माभिः तदा तदा श्रूयन्ते द्वैतवेदान्तविदुषां प्रवचनेन। एवमेव अद्यापि अतीव विलक्षणतया तेजोतः तथा आपः पृथिवी शरीररूप अधिकार रूप शब्दान्तरेभ्यः तदभिध्यानादेव तन्लिङ्गार्थः विपर्येण तु क्रमोत उपपद्यते च अन्तरा विज्ञानमनसि क्रमेण तन्लिङ्गात् इत्येत् न अविशेषात् चराचरं व्यपात्रे स्यात् अद्यपदेशो भास्तः तद्भावभावित्वात् इति सूत्राणि इदं जगदधिकरणं
सार्धचतुर्वादनात् प्राक् अहं समापयितुं प्रयते। इदम् अधिकरणं द्वितीयाध्यायस्य तृतीयपादे द्वितीयम् अधिकरणं। सामान्यतः अत्र सूत्राणाम् अर्थो वर्ण्यते वस्तुतः अन्तिमसूत्रे ईषत् विवरणं क्रियते। संगतिः एवं वर्तते। अविरोधाध्यायः इति अस्य अध्यायस्य नाम। तत्र प्रथमपादद्वितीयेन स्मृति तर्काभ्यां ब्रह्मकारणत्वस्य श्रौतस्य विरोधः नास्ति उक्तम्। अत्र तावत् विरोधाभावः उपपाद्यते। तृतीये पादे ब्रह्म व्यतिरिक्तं सर्वं ब्रह्मकार्यम् इति उपादनेन, एवम् उपादनेन सर्वजगत्कारणं सुस्थिरं भवति। इतः पूर्वं प्रियदधिकरणे सर्वस्यापि ब्रह्मव्यतिरिक्तस्य ब्रह्मकार्यत्वम् उक्तम्। असम्भवस्तु ततः अनुपपत्तेः इति सूत्रेण। इदं सूत्रं तेजोतः तथाख्याः इति प्रासङ्गिकम्। ब्रह्मव्यतिरिक्तस्य सर्वस्यापि ब्रह्मकार्यत्वं वक्तव्यं तदानीमेव एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा युज्येत इति तस्य सूत्रस्य अर्थः। तेजोतः तथाख्याः इति सूत्रेण अनन्तरम् आपः पृथिवी अधिकाररूपशब्दान्तरेभ्यः इति सूत्रैश्च पूर्वपक्षः क्रियते। आकाशात् वायुः, वायोरग्निः, अग्नेरापः, अद्य पृथिवी इत्यस्ति किल। तत्र आकाशस्य ब्रह्मकार्यत्वं भवतु। एतेन मातरिश्वा व्याख्यातः इति सूत्रेण वायोः अपि ब्रह्मकार्यत्वं भवतु। अग्नेः, अपां, पृथिव्याश्च क्रमेण उत्पत्तिर्भवति। अग्नेः आवः जायन्ते, अभ्यः पृथिवी जायते इत्येव स्वीक्रियताम्। तेजोतः तथा हि अतः मातरिश्वरः एव तेजः भवति। तथा हि आहरितिः वायोः अग्निः। अत्र सिद्धान्तः किञ्चित् सूचनीयः। सिद्धान्तः ब्रह्मणः एव एतत् सर्वं साक्षात् जायते। तत्तत् अव्यवहित भूतशरीरकात् परमात्मनः तत्तद्भूतस्य दृष्टिः इति सिद्धान्तः। अत्र पूर्वपक्षे एवं नास्ति। केवलं वायोः अग्निः जायते, केवलम् अग्नेः आपः जायन्ते, अभ्यः केवलाभ्यः पृथिवी जायते इति। अधिकाररूपशब्दान्तरेभ्यः इति सूत्रेण अन्यशब्देन कथं पृथिवी उच्यते इति प्रश्नस्य समाधानं दत्तम्। अधिकारोणां प्रस्तावः महाभूतसृष्टिक्रमे अन्नम् इति प्रस्तावः वर्तते। अन्नम् इति उल्लेखः वर्तते। सा अन्नमभिसंसा इति। एवमेव रूपं यत् पृष्टं तदन्नस्य इत्यस्ति छान्दोग्ये। अन्नस्य रूपं पृष्ठरूपं, पृष्ठरूपं तावत् पृथिव्याः रूपं। पृष्ठस्य कथनेन पृष्ठशब्देन अन्नशब्देन पृथिवी एव उच्यते। शब्दान्तरमपि वर्तते। समाने प्रकरणे छान्दोग्यसमानप्रकरणे तैत्तिरीये अन्नशब्दः वर्तते इति संक्षेपेण पूर्वपक्षः अत्र उक्तः।
सिद्धान्तः भगवानेव तत्तत् अव्यवहित शरीरकः सन् कारणं भवति। सर्वविज्ञानादेव तन्निन्दात् अभिध्यानम् आभिमुख्येन ध्यानं सङ्कल्पः बहुभवन सङ्कल्पः बहुस्यां प्रजायेय इति भगवान् सङ्कल्पयति। एवं सङ्कल्प्य सर्वाणि भूतानि सृजति चेत् स एव सर्वस्यापि स्रष्टा इति वर्तते। तदेव लिङ्गं तल्लिङ्गात् तत् परमात्मकारणत्वं परमात्मकारणत्वे लिङ्गात् सः परमात्मैव तत् अव्यवहितशरीरकं कारणं भवति इत्यर्थः। तदनन्तरं प्रश्नः कृतः एतस्मात् जायते प्राणः मनः सर्वेन्द्रियाणि च खं वायु ज्योतिः आपः पृथिवी विश्वस्य कारिणी इत्यस्ति। तत्र क्रमः भिन्नः दृश्यते। एतस्मात् जायते प्राणः मनः इत्यस्ति, सर्वेन्द्रियाणि च इत्युक्त्वा अनन्तरं भूतदृष्टिः उक्तः इति प्रश्नः। तत्र समाधानम् इदम् अस्माकं सिद्धान्ते एव उपद्यते इति सिद्धान्ती वदति। कथं सर्वस्यापि ब्रह्मकार्यत्वे एतस्मात् प्राणो जायते एतस्मात् पृथिवी जायते इति अन्वयः वक्तुं शक्यते। यदि पूर्वपूर्वभूतम् उत्तरोत्तरभूतं प्रति कारणमित्युच्यते अयं क्रमः बाधितस्य। अतः सिद्धान्तस्यैव उपपत्तिर्वर्तते श्रुतम्। अनन्तरसूत्रम् अन्तरा विज्ञानमपि श्रमेण तन्निन्दा इति चेत् न अविशेषः इति। पूर्वपक्षी पृच्छति सर्वाणि इन्द्रियाणि सर्वाणि भूतानि सर्वाणि तन्मात्रा विशिष्टानि अथवा सर्वाः तन्मात्राः क्रमेणैव अत्र प्रतिपाद्यन्ते श्लोके श्रौते श्लोके एतस्मात् जायते प्राणः इत्यत्र। विज्ञानं नाम इन्द्रियं विज्ञानसाधनं विज्ञानशब्देन उच्यते तथा व्युत्पत्तिः कर्तुं शक्यते। विज्ञानमपि अन्तरा ऊर्ध्वः एतस्मात् जायते प्राणः इत्यस्ति च तत्र एतस्मात् इत्यनन्तरं तन्मात्राणां स्थापनं कर्तव्यम्। तदनन्तरं खं वायुः इत्यत्र भूतानि युक्तानि मध्ये मनः सर्वेन्द्रियाणि च इत्यस्ति च मनः सर्वेन्द्रियाणि इति यदुक्तं तदेव विज्ञानमपि इति शब्देन सूत्रे उक्तम्। विज्ञानमपि मनः इन्द्रियाणि च अन्तरा उक्तानि भवन्ति। किम् अत्र विवक्षितं पूर्वपक्षिणा इति चेत् पश्यतु अत्र कोऽपि क्रमस्य विरोधः नास्ति, विपर्ययः कोऽपि नास्ति। तन्मात्राः पञ्चतन्मात्राः भवन्ति, भूतानि भवन्ति, मध्ये विज्ञानमनसोः ग्रहणं वर्तते, क्रमः उपपद्यते इति सामान्यतः शङ्का। वेदान्तदीपे इयं रीतिः वर्तते, भाष्यकारेषु एवं रीतिः नोक्ता भाष्ये। तैरपि एतादृशरीत्या उक्तमस्ति। अत्र क्रमस्य भङ्गो नास्ति इति पूर्वपक्षः। पूर्वपक्षिणाम् अभिप्रायः प्राणः मनः सर्वेन्द्रियाणि च खम् इत्यस्ति किल। प्राणः इत्यनेन मुख्यप्राणः उक्तश्चेत् खं वायुः इत्यत्र वायुः उक्तः भवति। क्रमः बाधितः किल इति चेत् पूर्वपक्षिणाम् अभिप्रायः प्राणः मनः सर्वेन्द्रियाणि इति तृतीयमपि अन्तराविज्ञानमपि इत्यनेन दृश्यते। तन्मात्राः प्रथमतः आकाशादिभूतपञ्चकम् अनन्तरं तन्मध्ये एतेषां दृष्टिः उक्ता। एवमेव दृष्टिः क्रमविशिष्टा दृष्टिः इति काचित् शङ्का। तथा दृष्टिः भवतु इति चेत् अविशेषात् एतस्मात् इत्यस्य प्रत्येकम् अन्वयेपि इयं श्रुतिः उपन्ना।
एतस्मात् प्राणो जायते, एतस्मात् मनः जायते, एतस्मात् इन्द्रियाणि जायन्ते, प्रत्येकमन्वये दोषाः नास्ति। अतः अत्र खण्डितदृष्टिः वर्तते। अपि च एतादृशरीत्या पूर्वपक्षकरणम् इष्टं सुत्यन्तरेषु एतादृशक्रमः कुत्रापि न उक्तः। अतः मया एतावदेव अत्र उच्यते। बहु विवरणीयं वर्तते। पूर्वादिस्थितिः अत्र उपात्ता वर्तते। मम तु दृष्टिः अनन्तरसूत्रे वर्तते। चराचरं व्यपाचयस्तु स्यात् तस्योपदेशः भाक्तः तद्भावभावित्वात् इति अन्तिमं सूत्रम्। अत्र प्रश्नः क्रियते, भवता किम् उक्तम्? अग्नेरपः इत्यत्र अग्निशरीरकात् परमात्मनः आपो जायन्ते इत्यर्थवर्णनं कृतम्। अग्नेः इति वर्तते। अग्निशब्देन परमात्मा कथं लभ्यते? कुतः न लभ्येत? कुतः न लभ्येत इति चेत् लोके यथा व्युत्पत्तिः आसादिता तथैव अर्थवर्णनं कर्तव्यम्। लोके शब्दस्य यया रीत्या व्युत्पत्तिः सम्पादिता तैव रीत्या अर्थवर्णने क्रियमाणे एव लोकवेदाधिकरणन्यायः उत्पन्नः भवति। भवद्भिस्तु अग्नेः इत्यस्य अग्निशरीरकं ब्रह्म इति ब्रह्मणः इति अग्निशरीरकस्य ब्रह्मणः इति अर्थवर्णनं कथं क्रियते इति प्रश्नः। लोकव्युत्पत्तिविरुद्धमिदम् इति प्रश्ने चराचरं व्यपाश्रयस्तु स्यात् तद्व्यपदेशः भाक्तः। चराचरं व्यपाश्रयः, व्यपाश्रयः नाम सम्बन्धी इत्यर्थः। चराचरसम्बन्धी यः व्यपदेशः घटः पटः इत्यादयः व्यपदेशाः अत्र व्यपदेशरूपेण दृश्यन्ते। व्यपदेशो नाम वाचकशब्दः। चराचरं व्यपाश्रयस्तु स्यात् तद्व्यपदेशः वाचकशब्दः भूत्वा प्रयुज्यते, वाच्यैकदेशे प्रयुज्यते इत्यर्थः। अत्र उक्तः भवति चेत् सर्वेषां शब्दानां मुख्यं वाच्यं परमात्मा। सर्वेषां शब्दानां मुख्यं वाच्यं परमात्मा इत्यस्य नायमर्थः तत्र अन्यदपि मुख्यं वाच्यमस्ति अथवा वृत्त्यन्तरेण अन्यदपि मुख्यं भवति एवं नार्थः। सर्वेषां शब्दानां व्युत्पत्तिः परमात्मन्येव वर्तते। नतात्म सर्ववचसां प्रतिष्ठा एतत् शास्त्रम्। वेदैश्च सर्वैः अहमेव वेद्यः इत्यादि बहूनि वाक्यानि तत्र व्याख्याभिः उपादीयन्ते। अस्माकम् उपपादने तात्पर्यं पश्यतु, सर्वे शब्दाः पूर्ववाचिकाः। तद् एकदेशे अग्न्यादिषु घटपटादिषु भूत्वा प्रयुज्यन्ते। चराचरं व्यपाश्रयस्तु स्यात् तद्व्यपदेशः अर्थः सद्भावभावित्वात्। सद्भावभावित्वात् इत्यस्य अर्थवर्णनम् अनन्तरं भवतु। किम् अर्थम्? लोके एवं व्युत्पत्तिः आसादिता घटशब्दस्य घटत्वविशिष्टः अर्थः इति। अस्माकं सिद्धान्ते घटशब्दस्य घटत्वविशिष्टे आकृत्यधिकरणमपि तथा योजितं वर्तते। भाष्यकारेषु आकृत्यधिकरणस्य विवरणं न कृतम्। आकृत्यधिकरणस्य शाब्दभाष्ये रीत्या यत् अर्थवर्णनं कृतं तद् अर्थं समर्थम् आश्रित्य अर्वाचीनैः आचार्यैः सूत्राणाम् अर्थवर्णनं कृतं। भाष्यकारेषु आकृत्यधिकरणसूत्राणाम् अर्थवर्णनं न कृतं। यथा अर्वाचीनस्य अर्थवर्णनं कृतं तथा न कृतं। परन्तु आकृत्यधिकरणस्य अयं विषयः, अयं सिद्धान्तः विशिष्टे शक्तिरिति एवम् अस्माकं रीतिः। अत्र पश्यतु, विशिष्टे शक्ति घटशब्दस्य घटत्वविशिष्टघटविशिष्टे परमात्मनि शक्तिः भूत्वा प्रयुज्यते। घटम् आनय, घटं पश्य इत्यादौ भूत्वा प्रयोगः क्रियते। अर्थश्रवणमपि भवति अन्यस्य। एवं क्रियते चेत् प्रश्नः भवति, लक्षणा वा इति। तत्र पक्षद्वयं वर्तते। केचित् वदन्ति लक्षणा नास्ति इति। कथमिति चेत्
अन्तर्यामित्वेन रूपेण भगवान् तत्र वाच्यो भवति। इमामेव वृत्तिम् अपरिवर्तनवृत्तिरिति ब्रुवन्ति सिद्धान्ते। अपरिवर्तनवृत्तिर्नाम अत्र परिवर्तनं नास्ति। भगवत्पर्यन्तम् इयं वृत्तिः गच्छति इत्यर्थः। प्रश्नः कः ततः व्युत्पत्तितत्रैव गृहीता इति। भवतु व्युत्पत्तितत्र गृहीता, तेन विरोधः कोऽपि नास्ति। कुतः लोके कश्चित् जनः अनधिगतवेदान्तः घटतत्त्वस्य घटत्वविशिष्टे सत्यं गृह्णीय न तत्र निषेधः। तदुपरि शक्तिः नास्ति इति निषेधज्ञानं तस्य नास्ति। निषेधज्ञानं नास्ति चेत् तर्हि अन्यदपि योज्यताम् इति प्रश्नः भवति किल। निषेधज्ञानं न केवलं नास्ति, प्रमाणान्तरञ्च वर्तते। एवमेव उपासनं क्रियते। निषेधज्ञानाभावः केवलं न साधकः, किन्तु प्रमाणञ्च वर्तते। बहूनि वेदवाक्यानि वक्तव्यानि भवन्ति। मया एकं श्रुतिवाक्यम् उक्तं तथा सर्ववचनताम् इति। अस्तु, इदानीम् एतादृशरीत्या स्मरणं क्रियते किल भवतां, तत्र कोऽपि लोकन्यायः वर्तते वा इति चेत् वर्तते। पुरुषः योषिच्छण्ड आत्मा गौरश्वः सर्वभिर्जातः इति स्मृतिवाक्यम् उपास्यते। लोकन्यायः वर्तते। लोके हि अपृथक्सिद्धधर्मवाचकानां शब्दानां स्व अपृथक्सिद्धि निरूपकपर्यन्तं बोधकत्वं दृष्टम्। मीमांसकसम्मतम् आकृत्यधिकरणं स्वीक्रियताम्। गोशब्दस्य गोत्वमर्थः आकृतिरर्थः, परन्तु गामालय इत्यादौ गोशब्दात् गोत्वाश्रयोऽपि ज्ञायते। तत्र विचारः भवतु, तत्र लक्षणया लभ्यते वा, आक्षेपात् लभ्यते वा, अनुमानेन लभ्यते वा इति विचारः भवतु। परन्तु कुतः अयं विलम्बः? गोशब्दे प्रयुक्ते आश्रयस्य गोत्वाश्रयस्य सपद्येव ग्रहणं भवति। तत्र नियामकं किम्? अपृथक्सिद्धं नाम स्वरूपसम्बन्धः। गोत्रस्य तदाश्रयस्य च स्वरूपसम्बन्धः। पृथक् स्थिति प्रतिपत्ति व्यवहार अनर्थकं तदेव अपृथक्सिद्धिशब्देन उच्यते स्वरूपसम्बन्धः इति। एतादृशस्वरूपसम्बन्धः यत्र नास्ति, दण्डी इत्यत्र नास्ति। दण्डशब्दे प्रयुक्ते दण्डिनः ग्रहणं न भवति। गोत्ववाचके शब्दे प्रयुक्ते गोत्रविशिष्टस्य भवति। गोत्रविशिष्टस्य शरीरस्य यथा भवति तथा तदर्थसिद्धस्य जीवस्य ततोपि सर्वसिद्धस्य सर्वान्तर्यामिणः परमात्मनोपि तत्र बुद्धिः भवति। परन्तु लोके नास्ति किल इति चेत् तदेव उक्तं तद्भावभावित्वात्। प्रकारिप्रतीति भावभावित्वात् प्रकारप्रतीतेः। प्रकारप्रतीतिर्नाम विशेषणतैकस्वभावः यः पदार्थः सः प्रकारशब्देन उच्यते। नैयायिकवासनां त्यज्यतां। नैयायिकमते तावत् विशेषणतया भावत्वं प्रकारत्वम्। अत्र तु विशेषणतैकस्वभावत्वम् अथवा विशेषणतैकस्वभावेन भासमानत्वम् इति स्वीक्रियते। गोत्वादयः विशेषणतैकस्वभावः तथैव भान्ति। अत्र विशेषणतैकस्वभावः यः पदार्थः भवति स पदार्थः विशेष्यं विना न भाति। अतएव भाट्यैः उक्तं गोत्वम् इति अहं गृह्णामि चेत् व्यक्तेः ग्रहणं भवति। गोः ग्रहणं नास्ति, गोत्वस्य ग्रहणं भवति, भाट्यैः खण्डितं वर्तते। अतः किं भवति अत्र प्रकारिप्रतीति भावभावित्वात् प्रकारभावस्य प्रतीतेः अत्र भूत्वाप्रयोगः इत्येव वक्तव्यम्। एतदेशे प्रयोगः इत्येव वक्तव्यम्। भाष्यकारैः वेदान्तप्रयोक्तं वेदान्तश्रवणेन व्युत्पत्तिः पूर्यते। वेदान्तश्रवणेन व्युत्पत्तिः पूर्णा भवति। अर्थव्युत्पन्नाः ये भवन्ति तेषां तावत् घटमालय घटं पश्य इत्यादौ एवमेव तत्र प्रश्नः भवति। वेदान्तिनः अपि घटमालये इत्यत्र ब्रह्म आनयन्ति वा? घटमालये
निगुणलक्षणानामस्ति तत्र द्वयं वाक्यं वाच्यैकदेशस्य परित्यागे वाच्यत्वं नापयति यद्यपि अत्र किञ्चित् क्लेशाः भवन्ति सुखमात्रतात्पर्येण कोऽपि शब्दः न प्रयुज्यते तत्र गदाधरभट्टाचार्येण निरूपितं वर्तते तत्र लक्षणैव इति सः नियमः तज्जन्यबोधविषयत्वप्रकारतः इत्यत्र तद्धर्मावच्छिन्नत्व अवच्छिन्नत्वं प्रकारतायाम् इति निवेश्यते बोधविषयत्वे तद्धर्मावच्छिन्नत्वं यदि न निवेश्यते तदानीम् एतादृश लाभः भवति इत्यक्तिवादे उक्तं तावदेव अहं वार्तयामि तत्र किं भवति तर्हि लक्षणं भवति किल चेत् अस्माभिः तथा न स्वीक्रियते तर्हि प्रश्नः भवति गविनित्यत्वम् इति प्रयोगः तत्र लक्षणं न स्वीक्रियते वा चेत् तैः एवं समाधानं दृश्यते केनचित् अन्वयितावच्छेदरूपेण केनचित् यद् भाति प्रकारतया विशेषतया वा भाति तत्र भागत्यागे च लक्षणा इति शब्दः नास्ति गविनित्यत्वम् इत्यत्र बोद्धुं कुरुकुलो भाति इति कृत्वा तत्र लक्षणा कर्तव्या इति परन्तु निरूढलक्षणापक्षश्रेया इति भाति अस्य किं नियामकमिति न ज्ञायते अन्वयितावच्छेदरूपेण यदि भाति तदानीं भागत्यागेपि लक्षणा इति शब्दः नास्ति इति विचारणीया वर्तते निरूढलक्षणापक्षः स्वीक्रियते अत्रैव द्वितीयं व्याख्यानं वर्तते अभाक्तः इत्येव चराचरव्यपाश्रयस्तु स्यात् तस्योपदेशः अभाक्तः तद्भावभावित्वात् तत्र प्रश्नः भवति तर्हि वेदान्तेषु लोके च ये शब्दाः प्रयुज्यन्ते ते शब्दाः ब्रह्मणि भाक्ताः इत्यस्य प्रश्नः ब्रह्मणि अभाक्तः के शब्दाः वेदान्ते न उपनिषत्सु लोके च प्रयुज्यमानाः अग्न्यादिशब्दाः भाक्ताः स्युः इति प्रश्नः समाधानं किम् उच्यते अभाक्तः भाक्ताः स्युः इति प्रष्टुतः अभिप्रायः व्युत्पत्तिस्तावत् तत्प्रसिद्धे अग्न्यादौ आसादिता वर्तते परन्तु ब्रह्मपर्यन्तं ग्रहणम् इत्युच्यते भवद्भिः तस्य लक्षणैव घटशब्दस्य घटविशिष्टभूतपर्यन्तम् अर्थः गङ्गाशब्दस्य गङ्गाविशिष्टतीरम् अर्थः इत्युक्तौ लक्ष्यत्वमेव किल भवति इति तत्र प्रश्नः तत्र समाधानम् उच्यते चराचरव्यपाश्रयस्तु स्यात् तद्व्यपदेशः तद्वाचकशब्दः चराचर सम्बन्धी तद्वाचकशब्दः अभक्तः तद्भावभावित्वात् तद्भाव ब्रह्मभावभावित्वात् भावो नाम अनुप्रवेशः ब्रह्मणः अनुप्रवेशेनैव भावित्वं भवति वाचकभावः वाचकत्वं भवति तेनैव शब्दाः वाचकत्वं हि ब्रह्म अनुप्रवेशप्रयुक्तम् अनेन जीवेन आत्मना प्रविश्य नामरूपे व्याकरणमये अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरणमये तत्र अर्थत्रयं वर्तते एकम् अर्थं वदामि सिंहेन भूत्वा बहवो वयास्ताः इदं वाक्यम् अन्यत्रापि ग्रन्थे दृष्टं एतादृश उदाहरणं वर्तते अस्यैव वाक्यस्य अर्थं वर्णयामि अनेन जीवेन आत्मना अनुप्रविश्य अनेन जीवेन आत्मना इत्यस्य मच्छरीरभूतेन अनेन जीवेन अनुप्रविश्य इति एकं व्याख्यानं कुर्वन्ति परन्तु एवं नास्ति आत्मना स्वरूपेण जीवेन जीवशरीरकेण आत्मना मया अनुप्रविश्य इति तर्हि जीवशरीरकेण मया आत्मना अनुप्रविश्य जीवशरीरकेण मया स्वरूपेण अनुप्रविश्य इत्युक्तौ किं लभ्यते जीवशरीरकेण इति लभ्यते इति प्रश्नः स्यात् किल तस्य समाधानम् एवं
अनुप्रवेशः आत्मतया अनुप्रवेशः आत्मतया इति तावत् प्रयोजने तृतीया भवति अध्ययनार्थं वदति इति वदति आत्मतया नियन्तृत्वेन अथवा नियन्तृत्वाय नियन्तृत्वार्थम् अध्ययनेन वदति इति वदति नियमनार्थम् अहम् अनुप्रविशामि जीवेन इत्युक्ते किल कथम् चेत् परमात्मा विभुः अतः जीवविशिष्टः सन् तत्र शरीरे तत्र अचेतनपदार्थेषु अनुप्रवेशं करोति प्रश्नः परमात्मा विभुः किल सर्वदा तत्र सर्वत्र व्याप्नोति अनुप्रवेशः कथम् इति चेत् तत्र सर्वेषु सिद्धान्तेषु विचारः क्रियते अयम् अन्यः अनुप्रवेशः केचित् अनुप्रविष्ट इव इति भागवते वर्तते अनुप्रविष्ट इव इति कश्चित् अर्थः वर्णितः वर्तते अस्तु जीवशरीरेण मया आत्मतया अनुप्रविश्य इति आत्मतया इत्यतः उक्तम् चेत् अन्तःप्रविष्टशास्त्राजनानाम् अन्य अनुप्रवेशशब्दस्तु अन्तःप्रवेशमात्रं वदति नियमनं अत्र नोक्तम् अन्तःप्रविष्टशास्त्राजनानाम् इति श्रुत्यन्तरे अयम् अनुप्रवेशः नियमनार्थम् इति लभ्यते अस्तु यत्करोतु इदानीं तथा अत्यावश्यकं नास्ति नामरूपे व्याकरवाणी इत्यस्ति किल तदत्र आवश्यकम् नामरूपव्याकरणं कुर्याम् जीवशरीरकर्तान् नामरूपव्याकरणं कुर्याम् तर्हि कोऽर्थः नामरूपव्याकरणं नाम कोऽर्थः नाम रूपञ्च तयोः व्याकरणं नाम व्याकरणं रूपव्याकरणं कोऽर्थः चेत् अयं शब्दः अमुमर्थं बोधयति वाक्यवाचकभावः यः वर्तते किल स एव नामव्याकरणम् इत्युच्यते वेदेन रूपे व्याकरोति तथा सति प्रजापतिः तत्र रूपव्याकरणं रूपव्याकरणं नाम पूर्वं तावत् सूक्ष्मरूपेण वर्तमाना प्रकृतिः इदानीं घटपटाध्यात्मना परिणता वर्तते किल तत् कर्तृत्वमेव रूपव्याकरणं तर्हि किं भवति भगवान् तस्य स्पष्टा विरधपूर्वमेति भगवान् रूपं कुर्वन् तादृशरूपविशिष्ट तत्तदाकारविशिष्टवस्तुनि अन्तःप्रविष्टः सन् तत्तच्छब्दवाक्यः भवति यतः जीवशरीरः सन् अनुप्रविश्य नामरूपव्याकरणं करोति इत्युक्तौ पृथक् किं वस्तु अस्ति सर्वं वस्तु सर्वदात्मकं जातं सर्वाणि रूपाणि भगवतः एव रूपाणि सर्वे तत्तच्छब्दवाच्यत्वं भगवत एव भवति इति सर्वतत्त्वादनन्तस्य दैवेवाहमवस्थितः मत्तः सर्वमिदं सर्वं मयि सर्वं सनातने इति प्रकारस्य वचनं शास्त्रदृष्ट्या उपदेशो वामदेववती इति सूत्रे तत्र उपात्तम् अस्ति भाष्यकारः इति तथा च किम् आगतम् चेत् सर्वे शब्दाः ब्रह्मपर्यन्तं वाचकः अत्र एकाम् युक्तिम् एकाम् अनुपत्तिं प्रदर्श्य समापयामि बह्व्यः अनुपत्तयः अत्र ग्रन्थेषु दृश्यन्ते समाधानप्रकारस्य अभिष्टाः वर्तन्ते ब्रह्मः भवति एकाम् अनुपत्तिः साधयो तत्ते सूत्रमस्ति सर्वे शब्दाः भगवद्वाचकाः इत्युक्तौ अस्मत्स्ववाचकाः व्याकरणशास्त्रे सप्तमी वाचकत्वार्थिका प्रायः तत्र वाचकत्वार्थिका सप्तमी इत्युक्ते अस्मत्त्वे साधयः भवन्ति तत्र समाधानं साधयः द्योतकाः इति वदामः चेत् तत्र क्लेशः नास्ति परन्तु साधयः वाचकाः इति पक्षः वर्तते किल तस्य कथं समाधानं करणीयम् इति चेत् व्याकरणशास्त्रं लिङ्गानुशासनम् इत्यस्ति नामलिङ्गानुशासनं कोशशास्त्रम् एतत् सर्वमपि लोकव्यवहारार्थं दृश्यते तथा सत्येव अत्र पर्यायत्वादिः न स्यात् अन्यथा सम्पूर्णकोशग्रन्थः स्यात् अनन्तरं संसर्गबोधः न स्यात् संसर्गबोधः रामः श्यामः इति प्रयोगे सति शब्दद्वयस्यात् ब्रह्मार्थस्य तत्र किम् अत्र बोधितं स्यात्
अतः एतत् सर्वमपि यद्यपि रामः श्यामः इत्यत्र कथञ्चित् वक्तुं शक्यते विशेषणद्वारा प्रवृत्तिनिमित्तभेदः उपमादयितुं शक्यते परन्तु संसर्गबोधे क्लेशः भवति तत्र क्लेशः भवति तत्र यत्र भेदसम्बन्धः भवति तादृशस्तरे क्लेशः भवति ब्रह्मणः कर्मत्वं कथं भवति घटमालय इत्यत्र ब्रह्मनिष्ठं कर्मत्वं वक्तुं न शक्यते एतादृशप्रश्नानां सर्वेषामपि लोकव्यवहारानुबन्धत्वात् एतेषां शास्त्राणां न दोषः एकं समाधानं किन्तु अन्यसमाधस्ति अन्योपि कश्चित् प्रश्नः वर्तते अचित्त अस्ति धेनो हट् हट् प्रत्ययः विहितः तत्र अचित्त इति शब्दस्य अप्राण इति व्याख्यानं व्याकरणशास्त्रे धेनोः हट् इति तत्र शास्त्रीतम् आपुपितम् इति तत्र इतं प्रत्ययः भवति चेत् तत्र भवति अपूपशब्दात् समूहास्ते आपूपितम् इति भवति आपूपितम् शास्त्रीतम् तद्वत् धैनुकम् धेनोः धैनुकम् साहित्यिकम् इति आस्तिकम् इति भवति तत् अचित्त इति विषये प्रश्नः अप्राणिवाचकाः इत्युक्तं किल तर्हि तत्प्रत्यादीत अप्राणिवाचको भवता स्वीकृतः इति तत्र समाधानम् एवमेव तत् व्याकरणशास्त्रं व्यवहारमुच्य प्रवर्तते इति वक्तुं शक्यते अथवा साक्षात् वाचकत्वम् साक्षात् वाच्यार्थः अप्राणिवाचकः भगवान् तावत् अन्तर्यामित्वेन वाच्यः इति प्रश्नान्तरं वर्तते इदं किञ्चित् विशिष्टं उक्त्वा विरमामि तुच्छमिति शब्दः असत् तुच्छम् अनिष्टम् इत्यादि शब्दाः वर्तन्ते तेषां शब्दानां ब्रह्मवाचकत्वमस्ति वा नित्ये तेषां शब्दानां ब्रह्मवाचकत्वं वर्तते इत्येव वदति असद्वा इदमग्राहति असद्वा इदमग्राहति असच्छब्दस्य तुच्छशब्दस्य पर्यायित्वमेव तर्हि असच्छब्दस्य तुच्छशब्दस्य पर्यायित्वस्य ब्रह्मणः तुच्छत्वं भवतां सिद्धान्ते तथा नास्ति असत् इत्यस्य एव अर्थः केनचित् आकारेण असत् इत्यर्थः तद्धेदं तर्हि अव्याकृतमासीत् श्रुतिः वदति असद्वा इदमग्राहति इति श्रुतिः वर्तते किं वदामः वयं तदेव पूर्वमेव अग्राहति इत्यपि श्रुतिरस्ति केनचित् आत्मना असत् इत्यर्थः सर्वात्मना असत् इति नार्थः सत्यसङ्गमिति शब्दस्य कोऽर्थः चेत् सत्यसङ्गमिति पदमेव नास्ति तत् वाक्यमिति उच्यते सत्यसङ्गं सन्ध्यापुत्रः इत्यादिषु पृथक् पदानि न सन्ति इत्यादि शब्दास्तु पृथक् पदानि नास्ति इत्येवं रीत्या तत्र वर्णनं क्रियते मया किमर्थम् अयमंशः उक्तः इति चेत् अयम् अंशः विशिष्टाद्वैतसिद्धान्ते प्रतितन्त्रसिद्धान्तः इति स्वीक्रियते प्रधानप्रतितन्त्रसिद्धान्तः इति स्वीक्रियते शरीरशरीरीभावः प्रधानप्रतितन्त्रसिद्धान्तः इति विशिष्टाद्वैतसिद्धान्ते स्वीक्रियते बहुना प्रसिद्धमस्ति तत् तद् अनुबन्धी अयं विषयः अयम् अनुबन्धी अयं विषयः सर्वे शब्दाः तत्र भगवद्वाचकाः इति तत्र इतोपि विचार्यांशः भवति परन्तु गते काले किञ्चित् अतिक्रम्यापि एतावत् मया उक्तम् एतदर्थं सर्वेषां कृते मम धन्यवादः विद्वद्भिः देवनाथाचार्यैः शतशः विचाराः प्रस्तावावसरे उपस्थिताः एते विषयाः अत्यन्तगहनाः अस्मिन् विषये गुरुचरणैः पण्डितरत्नं के.एस्.वरदाचार्यमहाभागैः स्वीयसर्वङ्कटाक्षव्याख्यायां बहुधा पराक्रान्तम् अपर्यवसानवृत्तिः यत् स्वीक्रियते कथम् अयं वृत्तिः अथवा अयं वृत्तिः स्वीकारयोग्या इति विषये अत्र एकः विषयः तैः प्रधानतया ज्ञापितः वर्तते नायं वाक्यार्थस्य विषयः किन्तु आलोचनार्थं विषयः घटः पटः इति उच्यते चेत् ब्रह्मपर्यन्तं केषां बोधः भवति चेत् न अस्मादृशाणां बोधः ये साक्षात्कृतपरावरतत्त्वाः ज्ञानिनः वर्तन्ते तेषां दृष्ट्या एव अपर्यवसानवृत्तिः
तयोः मध्ये एकः प्रश्नः अपि कृतः करिष्यते। कदाचित् चोरः इति दासीपुत्र विधवापुत्र इत्येवमादिरीत्या तत्र निन्दा अपि क्रियते। एतेषामपि शब्दानां परमात्मवाक्यत्वमस्ति वा इत्येते तत्र एकेषां ज्ञानिनाम् अनुभवः तैः तत्र विदर्शकत्वेन प्रदर्शितः। यदा कश्चित् सम्पूर्णब्रह्मज्ञाने निमग्नः आसीत् तदानीं तत्र कश्चन चोरः आगतः। चोरः आगत्य सः कञ्चित् पदार्थं स्वीकृतवान्। तदानीं तैः ब्रह्मनिष्ठैः तैः चोररूपी भगवान् आगत्य भगवान् स्वीकरोति। अतः तत्र उपनिषद्यपि एवं श्रूयते ब्रह्मदासाः ब्रह्मदाताः ब्रह्मैवे हितवाः इति ज्ञानिनां दृष्ट्या एव अयम् अनुभवः, न अस्मादृशानां सामान्यजनानां दृष्ट्या तैः इदानीं उच्यते। अतः सर्वं खण्डितं ब्रह्म इत्यादिष्वपि यः कोऽपि पदार्थः दृश्यते चेदपि तत्र ब्रह्मान्तर्यामित्वम् अपरिचितब्रह्माणाम् अस्माकं न भवति, किन्तु ज्ञानिनां दृष्ट्या एव इति तैः अत्र उच्यते। तत्र प्रसङ्गात्मकम् एतादृश अनेकविषयप्रस्तावकृभ्यः तत्र उपस्थितेभ्यः गरीयोभ्यः विद्वद्भ्यः सर्वेभ्यः अस्याः कलाशालायाः परतः अहं भारतां धन्यवादान् निवेदयामि। यतः विदुषां देशार्थं पण्डितभाषणं च इत्येव श्रूयते। पण्डितभाषणश्रवणानन्तर अस्माकं व्युत्पत्तेः परिपूर्तिः न भवति इति सर्वैः ज्ञातमेव। एतादृशाः गणीयान्ताः विद्वांसः पुनः पुनः अस्माकं कलाशालाम् आगत्य अस्मान् उद्बोधयन्तु इत्य पुनः पुनः पाठशालायाः पुरतः प्रदानार्थं समागताः अस्माकं कलाशालायाः प्रांशुपालाः विद्वांसः डाक्टर् प्रोफेसर् भाष्यं स्वामिनः एते कृपया प्रशस्तिप्रदानपूर्वं सन्निहितं फलम्। तत्र प्रथमः निरञ्जनभट्टः राष्ट्रीयसंस्कृतसंस्थानं शृङ्गेरी तत्र विजेतॄणां कलाकाङ्क्षिणो वयम् एतत् ऋषिकेशमठದ HMSC ಸಂಸ್ಕೃತ ಪಾಠಶಾಲಾ ಉಡುಪಿ. योगिनां दया पारम्यं ये अत्र आशितुम् आगताः तेभ्यः अपि प्रोत्साहनं प्रदीयते। अत्र तत्र जयरामगङ्गाधरभट्टः आगत्य प्रोत्साहं धनं स्वीकरोति। प्रवीणमञ्जुनाथभट्टः सुदर्शन दिनव्ययसहितं तत्र बहुमानं प्रदत्तं। प्रथमबहुमानं चतुस्सहस्रं, द्वितीयबहुमानं त्रिसहस्रम्, एवञ्च तृतीयं बहुमानं सहस्रद्वयम्। इदानीं स्वरावर्तते, अतः आचार्यान् अहं वदामि वाक्यद्वयम् अत्र प्रस्तोतव्यम्। संकल्पमानं प्रकल्पमानं वकल्पमानं उपलब्धं कृतं शेषोपदीयानि सम्भूतं भूतं चित्रकेतुप्रभाभान् सम्भवान् ज्योतिष्मागस्तेजस्वादवद्गुस्तवन्ति रोक्षपराजमाः शोभनशोभमाः कल्याणः
सुतप्रकाशेन मतिप्रकाशः मतिप्रकाशेन मतप्रकाशः मतप्रकाशेन गतिप्रकाशः गतिप्रकाशेन गतप्रकाशः अध्यक्षवर्यः विद्वांसः मुनिद्राविशासनः विद्वांसः देवनाथाचार्य महोदयाः विद्वांसः आत्मीय श्रीहरिदासभट्ट महोदयाः रविकुमार महाभागाः उपस्थिताः विद्वांसः संयोजकाः विद्वान् गंगाधरभट्ट महोदयाः अद्य प्रातः यावत् एतावत्पर्यन्तं यः कार्यक्रमः प्रचलितः तस्य समारोपसमारम्भः इदानीं मम अभिप्रायः अस्य कार्यक्रमस्य समारोहे एव मास्तु प्रतिदिनं यत्र कुत्रापि वा एतादृशकार्यक्रमः प्रचलति निरन्तरं सर्वत्र सर्वदा प्रचलतु इति आशयः वर्तते विद्वांसः एकत्र समावेशः सन्तः यत्र यत्र संस्कृतज्ञाः वर्तन्ते तत्र गत्वा एतादृशान् कार्यक्रमान् आयोजयन्तु इति मम प्रार्थना प्रातरारभ्य अद्य यावत् राज्यस्तरीय वेदान्तवाक्यार्थ प्रतियोगिता सञ्जाता तत्र ये विषयाः चर्चिताः विद्वद्भिः स्वसिद्धान्तानुसारेण सम्यक् निरूपितम् प्रशस्तिप्रदानार्थम् आहूतोऽहं महान् प्रमोदः श्री कृष्णाचार्य मेमोरियल ट्रस्ट इंटरनेशनल संस्था द्वारा इयं प्रतियोगिता आयोजिता तस्याः संस्थायाः कार्यकर्तृभ्यः आर्द्राणि वन्दनानि प्रतियोगितायां नमो वादं सुधास्मि संयोजकेभ्यः विद्वद्भ्यः गंगाधरभट्ट महोदयेभ्यः धन्यवादाः मंदरासन कार्यक्रम तन्निर्वोढुं कृपया ये मंदराज महाभागाः प्रशस्त वाचनां विदुषां धन्यवादार्पणम् अनेन कारणेन भवति इति मन्ये यतोहि पुनः पुनः अत्र समागमाय धन्यवादाञ्जलिबन्धः क्रियते यद्यपि इदं भवनं स्फुटं प्रारम्भात् बहु विद्वत्कर्णज वाक्यार्थगङ्गाजलैः स्फुटम् तस्यापि संरक्षितम् पुनरपि संरक्षणीयमस्ति तस्मात् प्रवासिकानां स्नेहः अस्माभिः याच्यते तस्मादर्थम् इदानीं वाक्यार्थपद्धतिं विशेषतः विशिष्य छात्रेभ्यः सम्बोध्य भवन्तः अपि एवमेव वाक्यार्थपठिता भवन्तु इति सूचिता तैः तस्मात् छात्राः श्रद्धया एतादृशपद्धतिं प्रथमतः वाक्शुद्धिः तत्रापि भाषासम्बरः आवश्यकः वाक्यार्थविषये ग्रन्थोपस्थितिः अबाधिततया प्रतिपादनकौशलमावश्यकम् एतत् एतैः पण्डितप्रकाण्डैः प्रदर्शितमिति मन्ये भवद्वयः अनुभूतमिति तस्मात् प्रथमतः सदाशिक्षस्थानं अलङ्कृत्य कार्यक्रममेवम् अतिसमीचीनतया निर्मूलेभ्यः मणित्रावलिशास्त्री महोदयेभ्यः किञ्चित् अभीष्टान् नूतनप्रदानेन देवनाथाचार्य महोदयेभ्यः अभिनन्देभ्यः
इदानीं मातृगीतनिर्धारणं कार्यक्रमं समाप्तं विषयः यावच्च